ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ದತ್ತಾತ್ರೇಯ ಜಯಂತಿ. ದತ್ತಾತ್ರೇಯ ಗುರುಗಳನ್ನು ಕಲಿಯುಗದ ದೇವರು ಅಂತ ಕರೀತಾರೆ. ಕಲಿಯುಗದಲ್ಲಿ ತಕ್ಷಣ ಫಲ ಕೊಡುವ ದೇವರು ಮತ್ತು ಗುರುಗಳೇ ದತ್ತಗುರುಗಳು. ಹಾಗಾಗಿ ಅವರನ್ನು ಸ್ಮರ್ತಗಾಮಿ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ. ಇವತ್ತು ಅಂದರೆ ದತ್ತಾತ್ರೇಯ ಜಯಂತಿಯ ದಿನ ನಾವು ಗುರುಗಳ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ದತ್ತಪಾದುಕಾ ಮಂತ್ರ ಅಂತ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಮತ್ತು ಸಂಜೆ ಭಕ್ತಿಯಿಂದ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಎಲ್ಲ ಇಷ್ಟಾರ್ಥಗಳು ಈಡೇರುತ್ತವೆ. ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಪಿತೃದೋಷ ಪರಿಹಾರವಾಗ್ತದೆ, ದೇಹಕ್ಕೆ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ಮತ್ತು ಸಕಲ ಕಷ್ಟ ಪರಿಹಾರವಾಗ್ತದೆ. ಈ ದಿನ ದತ್ತಗುರುಗಳ ದಿವ್ಯಶಕ್ತಿ ಭೂಮಿಯಲ್ಲಿ ಸಹಸ್ರಪಟ್ಟು ಹೆಚ್ಚು ಇರ್ತದೆ. ಹಾಗಾಗಿ ಇಂದು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ 1000 ಪಟ್ಟು ಅಧಿಕ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಇವತ್ತು ಈ 3 ಕೆಲಸಗಳನ್ನು ತಪ್ಪದೇ ಮಾಡಿ. ಮೊದಲನೇದು, ದತ್ತಾತ್ರೇಯ ಗುರುಗಳಿಗೆ ಗಂಧ, ಅರಶಿನ, ಕುಂಕುಮ ಮತ್ತು ಕೇಸರಿಯನ್ನು ಹಚ್ಚಿ. ಎರಡನೇದು, ಗುರುಗಳಿಗೆ ಹಳದಿ ಬಣ್ಣದ ಹೂವನ್ನೇ ಅರ್ಪಿಸಿ. ಮೂರನೇದು, ಇವತ್ತು ಗುರುಗಳಿಗೆ ಕೇಸರಿ ಇರುವ ಆಹಾರ ಪದಾರ್ಥಗಳನ್ನು ಅರ್ಪಿಸಿ. ಉದಾಹರಣೆಗೆ ಕೇಸರಿ ಹಾಕಿದ ಹಾಲು, ಕೇಸರಿ ಹಾಕಿದ ಲಡ್ಡು ಮುಂತಾದವುಗಳು. ದತ್ತಗುರುಗಳಿಗೆ 24 ಗುರುಗಳು ಇದ್ದರು. ಈ ಗುರುಗಳಲ್ಲಿ ಪಂಚಮಹಾಭೂತರು, ಪ್ರಾಣಿ ಪಕ್ಷಿಗಳು, ಒಬ್ಬರು ಕನ್ಯೆ ಮತ್ತು 2 ವೈಶ್ಯರು ಕೂಡ ಇದ್ದರು. ದತ್ತಾತ್ರೇಯ ಗುರುಗಳು ಹೇಳುವ ಪ್ರಕಾರ ಯಾರಿಂದಾದರೂ ನಾವು ಏನನ್ನಾದರೂ ಕಲಿತರೆ ಅವರು ನಮ್ಮ ಗುರುಗಳು ಎಂದು ಅರ್ಥ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಇವತ್ತಿನ ತಿಥಿ ಯಾವುದು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ತ್ರಯೋದಶಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸುಜಾತ ಎಂ ಬನಾಕರ್. ಸುಜಾತ ಅವರೇ, ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ಭಕ್ತಿಯಿಂದ ತಲಾ 108 ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ದತ್ತಗುರುಗಳಿಗೆ ಎಷ್ಟು ಕೈಗಳಿವೆ? A 4, B 5, C 6, D 7. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ದತ್ತಪಾದುಕಾ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ದತ್ತಾತ್ರೇಯಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಉಪೇಂದ್ರ ವಜ್ರಾಯುಧ ಪೂರ್ವದೇವೈಃ ಸಪೂರ್ವದೇವೈರ್ಮುನಿಭಿಶ್ಚ ಗೀತಂ ನೃಸಿಂಹ ಸಂಜ್ಞಂ ನಿಗಮಾಗಮಾದ್ಯಂ ಗಮಾಗಮಾದ್ಯಂತಕರಂ ಪ್ರಪದ್ಯೆ. ಉಪೇಂದ್ರ ವಜ್ರಾಯುಧ ಪೂರ್ವದೇವೈಃ ಸಪೂರ್ವದೇವೈರ್ಮುನಿಭಿಶ್ಚ ಗೀತಂ ನೃಸಿಂಹ ಸಂಜ್ಞಂ ನಿಗಮಾಗಮಾದ್ಯಂ ಗಮಾಗಮಾದ್ಯಂತಕರಂ ಪ್ರಪದ್ಯೆ. ಉಪೇಂದ್ರ ವಜ್ರಾಯುಧ ಪೂರ್ವದೇವೈಃ ಸಪೂರ್ವದೇವೈರ್ಮುನಿಭಿಶ್ಚ ಗೀತಂ ನೃಸಿಂಹ ಸಂಜ್ಞಂ ನಿಗಮಾಗಮಾದ್ಯಂ ಗಮಾಗಮಾದ್ಯಂತಕರಂ ಪ್ರಪದ್ಯೆ. ಉಪೇಂದ್ರ ವಜ್ರಾಯುಧ ಪೂರ್ವದೇವೈಃ ಸಪೂರ್ವದೇವೈರ್ಮುನಿಭಿಶ್ಚ ಗೀತಂ ನೃಸಿಂಹ ಸಂಜ್ಞಂ ನಿಗಮಾಗಮಾದ್ಯಂ ಗಮಾಗಮಾದ್ಯಂತಕರಂ ಪ್ರಪದ್ಯೆ. ಉಪೇಂದ್ರ ವಜ್ರಾಯುಧ ಪೂರ್ವದೇವೈಃ ಸಪೂರ್ವದೇವೈರ್ಮುನಿಭಿಶ್ಚ ಗೀತಂ ನೃಸಿಂಹ ಸಂಜ್ಞಂ ನಿಗಮಾಗಮಾದ್ಯಂ ಗಮಾಗಮಾದ್ಯಂತಕರಂ ಪ್ರಪದ್ಯೆ. ಉಪೇಂದ್ರ ವಜ್ರಾಯುಧ ಪೂರ್ವದೇವೈಃ ಸಪೂರ್ವದೇವೈರ್ಮುನಿಭಿಶ್ಚ ಗೀತಂ ನೃಸಿಂಹ ಸಂಜ್ಞಂ ನಿಗಮಾಗಮಾದ್ಯಂ ಗಮಾಗಮಾದ್ಯಂತಕರಂ ಪ್ರಪದ್ಯೆ. ಉಪೇಂದ್ರ ವಜ್ರಾಯುಧ ಪೂರ್ವದೇವೈಃ ಸಪೂರ್ವದೇವೈರ್ಮುನಿಭಿಶ್ಚ ಗೀತಂ ನೃಸಿಂಹ ಸಂಜ್ಞಂ ನಿಗಮಾಗಮಾದ್ಯಂ ಗಮಾಗಮಾದ್ಯಂತಕರಂ ಪ್ರಪದ್ಯೆ. ಉಪೇಂದ್ರ ವಜ್ರಾಯುಧ ಪೂರ್ವದೇವೈಃ ಸಪೂರ್ವದೇವೈರ್ಮುನಿಭಿಶ್ಚ ಗೀತಂ ನೃಸಿಂಹ ಸಂಜ್ಞಂ ನಿಗಮಾಗಮಾದ್ಯಂ ಗಮಾಗಮಾದ್ಯಂತಕರಂ ಪ್ರಪದ್ಯೆ. उपेन्द्रवज्रायुधपूर्वदेवैः सपूर्वदेवैर्मुनिभिश्च गीतं। नृसिंहसंज्ञं निगमागमाद्यं गमागमाद्यन्तकरं प्रपद्ये। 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 उपेन्द्रवज्रायुधपूर्वदेवैः सपूर्वदेवैर्मुनिभिश्च गीतम्। नृसिंहसंज्ञं निगमागमाद्यं गमागमाद्यन्तकरं प्रपद्ये। उपेन्द्रवज्रायुधपूर्वदेवैः सपूर्वदेवैर्मुनिभिश्च गीतं। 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 नृसिंहसंज्ञं निगमागमाद्यं गमागमाद्यन्तकरं प्रपद्ये। उपेन्द्रवज्रायुधपूर्वदेवैः सपूर्वदेवैर्मुनिभिश्च गीतम्। नृसिंहसंज्ञं निगमागमाद्यं गमागमाद्यन्तकरं प्रपद्ये। उपेन्द्रवज्रायुधपूर्वदेवैः सपूर्वदेवैर्मुनिभिश्च गीतं। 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 नृसिंहसंज्ञं निगमागमाद्यं गमागमाद्यन्तकरं प्रपद्ये।